कृपाकुसुम संकासम काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि संकासं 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 काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि संकासं
काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सन्तासं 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 काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं
प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं
दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं
दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् कृपाकुसुं सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि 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 सङ्कासं काश्यपेयं महादुतिं
दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं
दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं दमोरिं सर्वपापघ्नं
प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं
काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि सङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्